नमस्कारः सर्वेभ्यः। अष्टाध्यायीकक्षार्थं सर्वेभ्यः स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तवश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। अज्ञानान्धस्य लोकस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ द्वितीयाध्याये चतुर्थः पादः। स्नेहा अस्ति वा? अहमस्मि महोदय। महोदय श्रूयते वा? एकं क्षणं श्रूयते वा? आं महोदय श्रूयते। अथ पाणिनीयसूत्रपाठे द्वितीयाध्याये चतुर्थः पादः। अथ पाणिनीयसूत्रपाठे द्वितीयाध्याये चतुर्थः पादः। अथ पाणिनीयसूत्रपाठे द्वितीयाध्याये चतुर्थः पादः। द्विगुरेकवचनम् द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् अनुवादे चरणानाम् अध्वर्युक्रतुरनपुंसकम् अध्ययनतो विप्रकृष्टाख्यानाम् जातिरप्राणिनाम् विशिष्टलिङ्गो नदीदेशो ग्रामाः विशिष्टलिङ्गो नदीदेशो ग्रामाः क्षुद्रजन्तवः येषां च विरोधः शाश्वतिकः शूद्राणामनिरवसितानाम् गवाश्वप्रभृतीनि च विभाषा वृक्षमृगतृणधान्यव्यञ्जन पशुशकुन्यश्ववडव पूर्वापराधरोत्तराणाम् विप्रतिषिद्धं चानधिकरणवाचि
विप्रतिषिद्धं चानधिकरणवाचि न दधिपय आदीनि न दधिपय आदीनि न दधिपय आदीनि अधिकरणैतावत्त्वे च अधिकरणैतावत्त्वे च अधिकरणैतावत्त्वे च विभाषा समीपे विभाषा समीपे विभाषा समीपे सनपुंसकम् सनपुंसकं सनपुंसकम् अव्ययीभावश्च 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 तत्पुरुषो नः कर्मधारयः तत्पुरुषो नञ्कर्मधारयः तत्पुरुषो नञ्कर्मधारयः संज्ञायां कन्थोषी नरेषु संज्ञायां कन्थोषी नरेषु संज्ञायां कन्थोषी नरेषु उपज्ञोपक्रमन्तदात्याचिख्यासायाम् उपज्ञोपक्रमं तदाद्याचिख्यासायाम् उपज्ञोपक्रमं तदाद्याचिख्यासायाम् उपज्ञोपक्रमन्तदात्याचिख्यासायाम् उपज्ञोपक्रमं तदाद्याचिख्यासायाम् उपज्ञोपक्रमं तदाद्याचिख्यासायाम् छायाबाहुल्ये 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 सभाराजा मनुष्यपूर्वा सभाराजा मनुष्यपूर्वा सभाराजा मनुष्यपूर्वा अशाला च अशाला च अशाला च विभाषा सेनासुराच्छाया विभाषा सेनासुराच्छाया विभाषा सेनासुराच्छाया शालानिशानाम् शालानिशानां शालानिशानाम् परवल्लिङ्गम् द्वन्द्वतत्पुरुषयोः परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः पूर्ववदश्ववडपौ पूर्ववदश्ववडवौ पूर्ववदश्ववडवौ हेमन्तशिशिरावहोरात्रे चच्छन्दसि हेमन्तशिशिरावहोरात्रे च छन्दसि हेमन्तशिशिरावहोरात्रे च छन्दसि रात्राह्नाः पुंसि रात्राह्नाः पुंसि रात्राह्नाः पुंसि अपथन्नपुंसकम् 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 अर्धर्चाः पुंसि च अर्धर्चाः पुंसि च अर्धर्चाः पुंसि च इदमोन्वादेशेषनुदात्तः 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 तृतीयादौ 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 इदमोन्वादेशेषनुदात्तस्तृतीयादौ
इदमोन्वादेशेषनुदात्तस्तृतीयादौ इदमोन्वादेशेषनुदात्तस्तृतीयादौ एतदस्त्रतसोः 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 रतसौचानुदात्तौ त्रतसौचानुदात्तौ त्रतसौचानुदात्तौ एतदस्त्रतसोस्त्रतसौचानुदात्तौ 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 द्वितीयाटौ स्वेनः द्वितीयाटौ स्वेनः द्वितीयाटौ स्वेनः आर्धधातुके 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 अदो जग्झिर्ल्यप्तिकिति अधो जग्धिर्ल्यप्तिकिति अधो जग्धिर्ल्यप्तिकिति लुङ्सनोर्घस्ल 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 घस्ल घञपोश्च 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 बहुलं छन्दसि बहुलं छन्दसि बहुलं छन्दसि लिट्यन्यतरस्याम् लिट्यन्यतरस्यां लिट्यन्यतरस्यां वेञो वयिः वेण्यो वयिः वेण्यो वयिः धन्यवादाः विहान अस्ति वा धन्यवादः हनोवधलिङि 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 लुङि च लुङि च आत्मनेपदेष्वन्यतरस्याम् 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 इणोगालुङि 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 नौगमिरबोधने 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 तनि च सनि च इङश्च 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 गाङ्लिटि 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 विभाषालुङृङोः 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 नौ च संश्चङोः नौ च संश्चङोः नौ च संश्चङोः अस्तेर्भूः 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 भ्रुवो वचिः ध्रुवो वचिः ध्रुवो वचिः चक्षिङः ख्याङ् चक्षिङः ख्यां चक्षिङः ख्यां वालिटि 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 अजेर्व्यघञपोः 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 वाचौ वायौ वायौ न्यक्षत्रियार्षङितो यूनिलुगणियोः नक्षत्रियार्षङितो यूनिलुगणियोः नक्षत्रियार्षङितो यूनिलुगणियोः पैलादिभ्यश्च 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 इङः प्राचाम् इञः प्राचाम् इञः प्राचाम् न तौल्बलिभ्यः न तौल्वलिभ्यः न तौल्वलिभ्यः
तद्राजस्य बहुषु तद्राजस्य बहुषु तेनैव स्त्रियाम् तेनैव स्त्रियाम् यस्कादिभ्यो गोत्रे यस्कादिभ्यो गोत्रे यञयोश्च यञोश्च अत्रिभृगुकुत्सवसिष्ठ अत्रिभृगुकुत्सवसिष्ठ गोतमाङ्गिरोभ्यश्च गोतमाङ्गिरोभ्यश्च अत्रिभृगुकुत्सवसिष्ठगोतमाङ्गिरोभ्यश्च अत्रिभृगुकुत्सवसिष्ठगोतमाङ्गिरोभ्यश्च बह्वच इञः प्राच्यभरतेषु बह्वच इञः प्राच्यभरतेषु न गोपवनादिभ्यः न गोपवनादिभ्यः तिककितवादिभ्यो द्वन्द्वे तिककितवादिभ्यो उपकादिभ्योऽन्यतरस्यामद्वन्द्वे उपकादिभ्योऽन्यतरस्यामद्वन्द्वे आगस्त्यकौण्डिन्ययोरगस्तिकुण्डिनच् आगस्त्यकौण्डिन्ययोरगस्तिकुण्डिनच् उपोधातु प्रातिपदिकयोः सुपोधातु प्रातिपदिकयोः अधिप्रभृतिभ्यः शपः प्रभृतिभ्यः शपः बहुलं छन्दसि बहुलं छन्दसि ञङोचि च यङोचि च जुहोत्यादिभ्यः श्लुः जुहोत्यादिभ्यः श्लुः बहुलं छन्दसि बहुलं छन्दसि गातिस्थाघुपा भूभ्यः सिचः परस्मैपदेषु गातिस्था घुपा भूभ्यः सिचः परस्मैपदेषु गातिस्था घुपा भूभ्यः सिचः परस्मैपदेषु विभाषाघ्राधेक्षाच्छासः विभाषाघ्राधेक्षाच्छासः तनादिभ्यस्तथासोः तनादिभ्यस्तथासोः मन्त्रे खसः वर्णशवृदहात् मन्त्रे खसः वर्णशहात् नशवृदहात् मन्त्रे खसः वर्णशवृदहात् मन्त्रे खसः वर्णशवृदहात् वृच्छृगमिजनिभ्यो लेः वृच्छृगमिजनिभ्यो लेः वृच्छृगमिजनिभ्यो लेः आमः आमः अव्ययादाप्सुपः अव्ययादाप्सुपः
नाभ्ययीभावादतों त्वपञ्चम्याः नाव्ययीभावादतों त्वपञ्चम्याः नाव्ययीभावादतों त्वपञ्चम्याः तृतीया सप्तम्योर्बहुलम् तृतीया सप्तम्योर्बहुलम् तृतीया सप्तम्योर्बहुलम् लुटः प्रथमस्य डारौ रसः लोटः प्रथमस्य डारौ रसः लोटः प्रथमस्य डारौ रसः द्विगुरुपत्न्योपक्रमं वेञो वयिर्नतौल्बलिभ्य आमः पञ्च द्विगुरुपत्न्योपक्रमौ वेयो वैर्नतौल्वलिभ्य आमः पञ्च वेयो वैर्नतौल्वलिभ्य आमः पञ्च इति पाणिनीयसूत्रपाठे द्वितीयाध्याये चतुर्थः पादः इति पाणिनीयसूत्रपाठे द्वितीयाध्याये चतुर्थः पादः इति पाणिनीयसूत्रपाठे द्वितीयाध्याये चतुर्थः पादः उत्तमं सम्यक् धन्यवादाः We will revise the previous pada now. Those who have not chanted the previous sessions, kindly raise your hand. First, we will give chance to others who have not yet participated. Geeta Kishore. Hari Om. Hari Om. Namaskar. Means I need to revise when you are saying, or I need to revise on my own? You can chant. Okay. Anabhihite karmani dvitiya tritiya cha hoschandasi antarantarena yukte Antarantarena. Sorry, क्षम्यताम्. अन्तरान्तरेण युक्ते कालाध्वनोरत्नन्तस्योगे अपवर्गे तृतीया सप्तमी पञ्चम्यौ कारकामध्ये कर्म प्रवचनीय युक्ते कारकामध्ये कर्म प्रवचनीय युक्ते द्वितीया यस्मादधिकं यस्य Just a minute. I'll get my specs, Mahodaya. Okay. यस्मादधिकं यस्य चेश्वरवचनं तत्र सप्तमी पञ्चम्य पाङ् परिभिः प्रतिदाने च यस्मात् गत्यर्थकर्मणि द्वितीया चतुर्थौ चेष्टायामनध्वनि चतुर्थी संप्रदाने क्रियार्थोपपदस्य च कर्मणि स्थानिनः तुमर्थाच्च भाववचनात् नमस्वस्ति स्वाहा स्वदालम्ब संयोगाच्च नमस्वस्ति स्वाहा स्वधालं वषड्योगाच्च नमस्वस्ति स्वस्ति स्वाहा स्वधा नमस्वस्ति स्वाहा स्वधालम्ब शंगो वषड्योगाच्च षड्योगाच्च मन्यकर्मण्यनादरे विभाषा प्राणिषु कर्तृकरणयोस्तृतीया
सह युक्ते प्रधाने येनाङ् विकारः। हाँ, धन्यवादः। येनाङ्ग विकारः। धन्यवादः महोदय। धन्यवादाः, सम्यक्तम्। अरुण कुमार महोदय, नमांसि महोदय। नमस्कारः। इत्थं भूतलक्षणे संयोन्यतरस्यां कर्मणि हेतौ अकर्तर्युणे पंचमी दूरान्तिकार्तैः दूरान्तिक गोइंग बैक अकर्तर्युणे पंचमी विभाषा गुणे विभाषा गुणे स्त्रियां षष्ठी हेतु प्रयोगे सर्व सर्वनाम्नस्तृतीया च I'm totally forgetting today. सर्वनाम्नस्तृतीया च I recited the whole thing that day. Next sutra, Mahoday. अपादाने पंचमी अन्यारादितरर्थे दिक्शब्दांचूतरपदा जाहि युक्ते षष्ट्यर्थः प्रत्ययेन येन पाद्वितीया पृथक् विना नानाविस्तृतीयान्यतरस्यां करणे च स्तोकाल्पकृच्छ्रकतिपयस्य सत्त्ववचनस्य दूरान्तिकार्तैः षष्ठ्यन्यतरस्यां दूरान्तिकार्तेभ्यो द्वितीया च सप्तम्यधिकरणे च यस्य च भावेन भावलक्षणम् षष्ठी चानाधरे अपादाने पंचमी षष्ठी चानादरे स्वामीश्वराधिपतिदायाद साक्षि प्रतिभू प्रसूतैश्च आयुक्त कुशलाभ्यां च सेवायाम्। धन्यवादः, सम्यक्तम्। अभ्यासः करणीयः। महोदय सम्यक्तं, धन्यवादाः। नेक्स्ट चित्रा भगिनी। नमस्कारः महोदय। नमस्कारः। यतश्च निर्धारणं पंचमी विभक्ति यतश्च निर्धारणं यतश्च ओके यतश्च निर्धारणं पंचमी विभक्ते साधु निपुणाभ्यामर्चायां सप्तम्यप्रतेः व्रसितोत्सुकाभ्यां तृतीया च नक्षत्रे च लुपि प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा संबोधने च सामन्त्रितम् एकवचनं संबुद्धिः षष्ठी शेषे ञो विदर्थस्य करणे अधिगर्तदयेषां कर्मणि क्रियः प्रतियत्ने रुचार्थानां भाववचनानामज्वरेः आशिशिनातः जासिनि प्रहननाटक्राथपिशां हिंसायां व्यपहृपणोः समर्थयोः दिवस्तदर्थस्य विभाषोपसर्गे द्वितीया ब्राह्मणे प्रेष्य भ्रुवोर्हविषो देवता संप्रदाने चतुर्थ्यर्थे बहुलं छन्दसि यजेश्चकरणे कृत्वोऽर्थप्रयोगे कालेऽधिकरणे कर्तृकर्मणयोः धन्यवादः। धन्यवादः, सम्यक्तम्। सीतारामन् महोदय।
नमस्ते महोदय। नमस्ते। चतुर्थ्यर्थे बहुलं छन्दसि यजेश्चकरणे कृत्वोऽर्थप्रयोगे कालेऽधिकरणे कर्तृकर्मणोः कृति अभयप्राप्तौ कर्मणि तस्य च वर्तमाने अधिकरणवाचिनश्च न लोकाव्ययनिष्ठा तृणां न लोकाव्ययनिष्ठ खलर्थतृणाम् अकेनोर्भविष्यदाथ अर्ण्ययोः कृत्यानां कर्तरिव तुल्यार्थैरतुलोपमाभ्यां तृतीयान्यतरस्यां चतुर्थी चाशिष्यायुष्य मद्रभद्रकुशलसुखार्थहितैः Last time, anabhita. अनभिहित इत्थं यतश्च प्रेष्य भ्रुवोस्त्रयोदश इति द्वितीयाध्याय इति पाणिनीयसूत्रपाठे द्वितीयाध्याये तृतीयः पादः। Samyuktam. In this last line, there is Pataveda, Anabhita, Ittam Bhuta Yatascha is also there. So we have learned like that, but here it is given Ittam Yatascha, that is also okay. Bhagyalakshmi Bhagini. अथ पाणिनीयसूत्रपाठे द्वितीयाध्यायस्य तृतीयः पादः। अनभिहिते श्रोतुं शक्यते वा महोदय? Amam Shikyate. अस्तु। अनभिहिते कर्मणि द्वितीया तृतीया च होश्छन्दसि अन्तरान्तरेण युक्ते कालाध्वनोरत्यन्तसंयोगे अपवर्गे तृतीया सप्तमी पंचम्यौकारकमध्ये कर्म प्रवचनीया युक्ते द्वितीया कर्म प्रवचनीय युक्ते कर्म प्रवचनीय युक्ते द्वितीया यस्मादधिकं यस्य चेश्वरवचनं तत्र सप्तमी पंचम्यपां परिभिः प्रतिनिधि प्रतिदाने च यस्मात् गत्यर्थकर्मणि द्वितीया चतुर्थ्यो चेष्टायमानध्वनि चेष्टायामनध्वनि गत्यर्थकर्मणि द्वितीया चतुर्थ्यर्थो द्वितीया चतुर्थ्यौ द्वितीया चतुर्थ्यौ गत्यर्थकर्मणि द्वितीया चतुर्थ्यौ चेष्टायामनध्वनि चतुर्थी संप्रदाने क्रियार्थोपपदस्य च कर्मणि स्थानिनः तुमर्थार्च भाववचनात् तुमर्थार्च भाववचनात् नमस्वस्ति स्वाहा स्वधालं वषड्योगाश्च योगाच्च मन्यकर्मण्यनादरे विभाषा प्राणिषु कर्तृकरणयोस्तृतीया सहयुक्ते प्रधाने एनाङ्गविकारः इत्थं भूतलक्षणे धन्यवादः सम्यक् धन्यवादः next anyone else would like to chant? Kindly raise your hand. I will see a few people who have chanted already, that is in the previous session. Anyone else who would like to chant? Shahji. Ram Ram from 21st Sutra. I'll try. Sure. Ittam bhuta lakshano lakshane ityan bhuta lakshane sangyonyatarasyam karmani hetau
अकर्तर्यणे पंचमी विभाषा गुणे स्त्रियां षष्ठी हेतु प्रयोगे तृतीया च अपादाने पंचमी तरर्ते दिक्शब्दांचुतर पदाजाहि युक्ते षष्ट्यतसर्थ प्रत्ययेन एन शा द्वितीया एन पा द्वितीया पृथग्वी नाभि तृतीया न्ययतरस्यां करणे च स्तोकाल्प कृच्छ कतिपयस्यासत्व वचनस्य कर्तैषष्ट्यान्यतरस्यां दूरान्तिकार्थैषष्ट्यन्यतरस्याम् धूरान्तिकार्त्ये षष्ट्यान्यतरस्यां धूरान्तिकार्त्येभ्यो द्वितीया च सप्तम्याधिकरणे च यस्य च भावने भावलक्षणं षष्ठी चानादरे स्वामीश्वराधिपति दायाद साक्षी प्रतिभूष सूतैश्च आयुक्त कुशलाभ्यां चासे वायाम धन्यवादः यतश्च निर्धारणं धन्यवादः सम्यक् थैंक यू रविचंद्र सीतारामन Which is नमस्कार the number? 41 41. Okay. यतश्च निर्धारणं पंचमी विभक्ते साधु निपुणाभ्यामच्छायां सप्तम्य प्रतेः प्रसितोत्सुकाभ्यां तृतीया च नक्षत्रे च लुपि प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा संबोधने च सामंत्रितम् एकवचनं संबुद्धिः षष्ठी शेषे न्योविदर्थस्य करणे अधिगर्थ दयेशां कर्मणि. I'm not able to see further. कृण्यः प्रति यत्ने रुजार्थानां भाववचनानामज्वरेः आशुषि नाथः जासि निप्रहरण नाटक्राथ पिशां हिंसायां जासि निप्रहरण नाटक्राथ जासि निप्रहण नाटक्राथ पिशां हिंसायां व्यवहृपणोः समर्थयोः दिवस्तदर्थस्य विभाषोपसर्गे द्वितीया ब्राह्मणे प्रेष्य ब्रुवोर्हविषो देवता संप्रदाने चतुर्थ्यर्थे बहुलं छन्दसि. अलम महोदय धन्यवाद Okay. सम्यक् you had one question. I will come to that in the end. Okay. Sujata. नमस्ते महोदय. नमस्कार. यजेश्चकरणे कृत्वोक्तप्रयोगे कालेऽधिकरणे कर्तृकर्मणः कृति उभयप्राप्तौ कर्मणि तस्य च वर्तमाने अधिकरणवाचिनश्च न लोकाव्ययनिष्ठा कलर्ततॄणाम् अखेनोर्भविष्यदाधमर्ण्ययोः कृत्यानां कर्तरिव तुल्यार्थैरतुलोपमाभ्यां तृतीयान्यतरस्यां
चतुर्थी चाशिष्यायुष्यमद्रभद्रकुशलसुखार्थहितैः अनभिहित इत्थं यतश्च प्रेष्य भ्रुवोस्त्रयोदश इति पाणिनीयसूत्रपाठे द्वितीयाध्याये तृतीयः पादः। उत्तमं भगिनि, सम्यक् उक्तं, धन्यवादाः। नेक्स्ट् हेमा शङ्कर। नमस्ते महोदय। नमस्कारः। अथ पाणिनीयसूत्रपाठे द्वितीयाध्याये तृतीयः पादः। अनभिहिते कर्मणि द्वितीया तृतीया च होश्छन्दसि अन्तरान्तरेण युक्ते कालाध्वनोरत्यन्तसंयोगे अपवर्गे तृतीया सप्तमी पञ्चम्यौकारकमध्ये कर्म प्रवचनीययुक्ते द्वितीया यस्मादधिकं यस्य चेश्वरवचनं तत्र सप्तमी पञ्चम्यपाङ्परिभिः प्रतिनिधि प्रतिदाने च यस्मात् गत्यर्थकर्मणि द्वितीया चतुर्थ्यो चेष्टायाम् अनध्वनि चतुर्थी संप्रदाने क्रियार्थोपपदस्य च कर्मणि स्थानिनः तुमर्थाच्च भाववचनात् नमस्वस्ति स्वाहा स्वधालम्ब षड्योगाच्च मन्यकर्मण्यनादरे विभाषा प्राणिषु कर्तृकरणयोस्तृतीया सहयुक्ते प्रधाने येनाङ्गविकारः इत्थं भूतलक्षणे शून्योन्यतरस्यां कर्मणि। धन्यवादः। धन्यवादाः. Next, anyone else who wants to chant, kindly raise your hand. Megharaj Bhagini. Namaskar Acharya. Namaskaraः. From where to chant? 21. 21. इत्थं भूतलक्षणे सज्ञोन्यतरस्यां कर्मणि हेतौ अकर्तृऋणे पञ्चमी विभाषा गुणे स्त्रियां षष्ठी हेतु प्रयोगे सर्वनाम्नस्तृतीया च अपादाने पञ्चमी शब्दांच्युत्तरपदा जाहि युक्ते षष्ट्यतसर्थ प्रत्ययेन एनपा द्वितीया पृथक् विना नानाभिस्तृतीयान्यतरस्यां करणे च स्तोकाल्पकृच्छ कतिपयस्या सत्ववचनस्य दूरान्तिकार्थे षष्ट्यन्यतरस्यां दूरान्तिकार्थेभ्यो द्वितीया च सप्तम्यधिकरणे च यस्य च भावेन भावलक्षणं षष्ठी चानादरे स्वामीश्वराधिपतिदायादसाक्षी प्रतिभू प्रसूतैश्च अयुक्तकुशलाभ्यां च सेवायाम्. उत्तमं, सम्यक् उक्तं, धन्यवादाः. Anyone else who would like to chant? Akila. नमस्ते महोदय. नमस्कारः. यतश्च निर्धारणं पञ्चमी विभक्ते साधुनिपुणाभ्यामर्चायां सप्तम्यप्रतेः प्रसितोत्सुकाभ्यां तृतीया च
नक्षत्रे च लुपि प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा सम्बोधने च सामन्त्रितम् एकवचनं सम्बुद्धिः षष्ठी शेषे ञो विदर्थस्य करणे अधिगर्तदयेषां कर्मणि प्रियः प्रतियत्ने रुजार्थानां भाववचनानामज्वरेः आशिषिनाथः जासि निप्रहण नाटक्राथ पिशां हिंसायां व्यवहृपणोः समर्थयोः दिवस्तदर्थस्य विभाषोपसर्गे द्वितीया ब्राह्मणे प्रेष्यभ्रुवोर्हविषो देवता सम्प्रदाने सम्पूर्णं वा महोदय? सम्पूर्णं वदतु। चतुर्थ्यर्थे बहुलं छन्दसि यजेश्च करणे कृत्वोऽर्थप्रयोगे कालेऽधिकरणे कर्तृकर्मणोः कृति उभयप्राप्तौ कर्मणि तस्य च वर्तमाने अधिकरणवाचिनश्च न लोकाव्ययनिष्ठा खलर्थतृणाम् अकेनोर्भविष्यदाधमर्ण्ययोः कृत्यानां कर्तरि वा तुल्यार्थैरतुलोपमाभ्यां तृतीयान्यतरस्यां चतुर्थी चाशिष्यायुष्यमद्रभद्रकुशलसुखार्थहितैः अनभिहितयित्तैयतश्च प्रेष्य भृगोस्त्रयोदश इति पाणिनीयसूत्रपाठे द्वितीयाध्याये तृतीयः पादः। धन्यवादः महोदय। धन्यवादः, सम्यक् उक्तम्। धन्यवादः। There is one question. Nalokabhya khalatatranam is there. Why is there no na tatadadhana here? So this is not Shashti Vibhakti here. So that is the answer. That is Shashti to differentiate. The Panini and the Sutrakara has done this. More about this will be learned in the higher stages, so I will not get into that. But this is correct. Nam, not Nam. Tatadadana is not here. Yeah. With this, we'll end today's class. Sarvebhyah dhanyavadah. Lokas samasta sukhino bhavantu. Sarvebhyah dhanyavadah. Agraja? Vadatu. Agraja, I'm finding it difficult to memorize. I completed first adhyaya first. Once I move to the second, I am mixing both charanas. So that is the problem. So in the initial also, even sir had mentioned, even I had mentioned, memorizing one pada or two padas is not a great task. But once you start memorizing and once you are through at least one adhyaya, then you face the difficulty in retaining what you have memorized and not getting confused in the new padas. The only thing which I think is you need to keep on practicing. Every day Parayanam should be done. Yeah. So once you need to see the book and read, then practice without seeing the book. So every day that Parayanam is usually seeing the book. Keep your book every day and chant every day. So if you chant in a medium pace to tell first and second adhyayas, it will take only 20 minutes. Maximum is 25 minutes. So even if you chant in a slow pace, you can finish within half an hour. So if you chant every day, if you do the Parayanam every day, that would be nice. And it will help you in the retention of the new padas. Agraja, now when I say Parayana, I should see and read, right? Yes. Okay. So that is one time you need to see and read. Okay. Then try memorizing.
So Okay. after that, based on your time availability, memorize the new sutras, say 20 sutras per day or something like that. And at the same time, recollect the previous pada, previous adhyaya, those sutras also. Yeah. Dhanyavad. It's more challenging than executing a project. But more interesting also. Yeah. Dhanyavad. Dhanyavadah. Ravichandran Modaya, did you have anything? You Yeah, can. sorry to prolong the same question. So I thought anywhere where r and rakaram and then gakaram and all come, it should mandate takaram, tavargam. Anything comes mandatorily, it will become na. I thought like runa, aruna, gana, like that. It will become like that. I thought not about vibhaktis. So that is the general understanding is correct. But there are some exceptions to that. Okay. Again, exceptions in the sense there is no rule which tells like that. Say rinam, rinam is also rinam is okay. Say rinam or something like that. So there is no specific rule saying na should come and na shouldn't come. Like that, there is no rule. The word itself is trina, but that logic doesn't occur here because here the pratyaya is trin. Basically, there if you see nalokabhyaya nishtha thalartha trin am. Trin is the pratyaya. So there, so we are telling the trinam and not trinam. Okay. Again, There is your understanding is. if you derive from the probably from the Maheshwara Sutram and put a cryptic acronym, then it is tran, like halvar, hal, hach, like that. Here it is not. It is not a pratyahara basically. That is, it is not an abbreviation. Oh. Trin is not abbreviation. It is a pratyaya suffix. Like we have sta, stavatu. Those kind of pratyas. We have trin basically. Tran pratyaya. It is not derived from Maheshwara Sutra. It is a pratyaya. Thanks, more. So we'll end this class here. Sarvebhyah.